ॐ श्री गुरुभ्यो नमः। हरि ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः संहृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति। शप्त्वार्थैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। दुःखाम्भोधे मध्यभाजित्रिगूढे क्रीडन् शैले यूथपोयौ वशाभिः सर्वान् जन्तूनद्यवर्तिष्ठशक्त्या त्वद्भक्तानां पुत्रनोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशक्वशक्त्या सोऽयं खेदानः प्रजानन् कदाचित् शैलभ्रान्ते घर्मदान्तः सरस्यां यूथैः सार्धं त्वत्प्रणुन्नोभिरेमे पूपूस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं विश्रान्तिदोषि स्वकाना त्वत्सेवाया वैभवात् दुर्निरोधं युध्यन्तन्तौ वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाक्रियसिद्ध्यै नक्राक्रान्तं हस्तिवर्यौ व्यधास्त्वम् आर्तिव्यक्तः प्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरिकारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तेन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य दीदीप्यते स्म एवद्वृत्तं पाञ्चमाञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं धिष्ण्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाव्य तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्यप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः
निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यै स्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादिदिशकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानकृतवति दानवैः सुरौघे मन्थानन्नयति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् वदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिवरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः याजात्वं भुजगमुखे करोऽसुरारीन् शुद्धाद्रौ शुभितजलोदरे ददानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठां वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे कुकरगतेन वर्ष्मणात्मम् निर्मग्नं क्षितिधरनाथ मुन्निनेत्थ उन्मग्ने झटिति ददाधराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे कैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमदजौन्नमद्गिरीन्द्रन्यस्तैकस्थिरकरहस्तपङ्कजं त्वाम् आभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुगुरुपातपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुदिविनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् भवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मीस्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजकालकालकूटम् अमरस्तुतिपादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यधास्त्रिधामन् अयरत्नमभूतधेवरत्नम् द्युतरुश्चाप् सरसस्सुरेषु तानि जगदीश भवत्परा ददानि कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलो विस्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिका व्यदारेत् सकलो बहुताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरप्यषिञ्चन्
अभिषेकजलानुपातिमुग्धत्पदपाङ्गैरवभूषिताङ्गवल्ली मणिकुण्डलपीतशैलहारप्रमुखैस्तामरादयोन्वभूषन् वरनस्त्रजमातभृङ्गनादा दधती सा कुचकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलितौ व्रीलविलासमाससाद गिरिशद्रुहिणादिसर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला रसादरसाममानिथैनां भुवनानां जननीमनन्यभावाम् त्वदुरो विलसत्तदीक्षण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमाददानि मदयन्ते खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेना अतिसम्माननया महासुरेभ्यः तारुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन्तराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनत्रिंशत्तमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु दानशरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयूथ्यकलहादिदिशा बभूवुः श्यामां वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वम् ईयूषकुम्भकलकं परिमुच्य सर्वे कृष्णाकुलाः प्रतिययुस्त्व दुरोजकुम्भे आत्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशान् अभियाचतो मून् विश्वस्य मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधाकलशमेषु ददत्सु सात्वम् दुश्चेष्टितं मम सहत्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्याः लीलाविलासगतिभिः समदासुधान्ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु देषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्धानुमर्धपरिपीतसुधौ व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गदे त्वयि सुरैः खलते व्यगृह्णन् घोरेऽथमूर्च्छदिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथमालिमुखान् शक्रो जघानबलिजं भवलान् सपाकान् शुष्कार्द्रदुष्करवधेन मुचौ च लूने फेनेन नारदगिराण्यरुणोरनन्त्वम्
योषावपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समङ्गिरिजया जगतः पदन्ते सुत्वा ब्रवीदभिमतन्त्वमथोऽधिरोधाः आरामसीमनिजकन्दुकघातलीलालोलायमाननयनाङ्कमनीं मनोज्ञाम् त्वामेष वीक्ष्य विगलद्वसनां मनोभूवेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्यदेवः वीर्यप्रमोक्षविकसत्परमार्थबोधः मन्मानितस्तव महत्त्वमुवाच देव्यै दत्तादृशस्त्वमभवाद्निकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम् शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोके चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितेर्विषण्णा तङ्काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशागमचरद्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूतचक्रकटवैष्णवदिव्यरूपं सा द्वादशे श्रवणपुण्यदिने भवन्तं पुण्याश्रवन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वन्तक्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपणीयमौञ्जीदण्डाजिनाक्षवलयादिभिरर्च्यमानः ते दीप्यमानबहुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राक् व्यावृण्वदेव धरणीं जलयन्नयासीः छत्रं परुष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसेतुषिद्वैरुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैष शङ्के आनीतमाशु मृगभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिष्य पादौ तत्तोऽयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्विजेषु
विश्वासदोनुददिदन्दिति चोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोऽभिलाल्यम् सत्त्वौ विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 31तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितौ विप्रसूनो वद त्वं वित्तं भक्तं हवनमवनीवापि सर्वं प्रदास्ये आमक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मान्त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिर्वृणु किममुनेद्यालपत्वां सदृप्यन् यस्मात् तत्पात्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धन् चासावगमतदर्पोऽपि गाढोपशान्त्यै पादत्रय्या यदि नुमुदितो विष्टभैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽयं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वम् निस्सन्देहन्ति कुलपतौ त्वय्यशेषार्पणन्तत् यातन्वाने मुमुक्षुर्षयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृथदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ तुण्डीतो यैरसि जगमुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीन् निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावत् दैत्यास्त्वनुमतिवृते भक्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राचिता स्मः युद्धो युद्धैरिति बलिगिरातीर्थपातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः कार्तीयीकन्दिशमम पदं किन्न विश्वेश्वरोऽसि आदं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्त्वं स्वयमुपगतो मानयन्नस्त्ववीप्माम् दर्पोच्छिद्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः
लोकस्ते स्तुत्रिदिव विजयी वासवत्वञ्च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णावलिप्तम् विप्रैः सन्तानितमखवरं पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधिक्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथाः कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्येम्बुपात्रेण मुनिः स्वगेहम् स्वल्पैरहोभिः कलशेन च कूपम् वापीं शरश्चानशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पति दृक्षुमेनं सप्ताहमास्वीति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिं युद्धूर्णमानः शरणय्ययौ त्वाम् हरान् त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदाते तत्कम्पकम्पेषु च तेषु भूयः ममं बुधेराविरभूर्महीयान् झषाकृते योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिम्बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोद्वरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यम् अनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।